గోవింద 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 श्रीगुरुभ्यो नमः। हरिः ओम्। वरुणस्य सुषुवाणस्य दशथेन्द्रियं वीर्यं परापततु तत्सगोऽसृद्भिरनुसमसर्पतु तत्सगोऽसृपागोऽसगोऽसृत्वम् अग्निना देवेन प्रथमे हन्ननुप्रायुङ्क्ता सरस्वत्या वाचा द्वितीये सवित्रा प्रसवेन तृतीये पूष्णा पशुभिश्चतुर्थे बृहस्पतिना ब्रह्मणा पञ्चमे इन्द्रेण देवेन षष्ठे वरुणेन स्वया देवतया सप्तमे सोमेन राज्ञाष्टमे त्वष्ट्रारूपेण नवमे विष्णुना यज्ञेनाप्नोत् यत्सगोऽसृपो भवन्ति इन्द्रियमेव तद्वीर्यं यजमान आप्नोति पूर्वावेदिर्भवति इन्द्रियस्य वीर्यस्यावरुद्ध्यै पुरस्तादुपसदागो सौम्येन प्रचरति सोमो वैरेतोधाः रेत एव तद्दधाति अन्तरात्वाष्ट्रेण रेत एव हितं द्रष्टारूपाणि विकरोति उपरिष्टाद्वैष्णवेन यज्ञो वै विष्णुः यज्ञ एवान्ततः प्रतिष्ठति जामिवा एतत् कुर्वन्ति यत्सद्यो दीक्षयन्ति सद्यः सोमं क्रीणन्ति पुण्डरिस्रजां प्रयच्छत्यजामित्वाय अङ्गिरसः सुवर्गल्लोकं यन्तः अप्सु दीक्षा तपसि प्रावेशयन् तत्पुण्डरीकमभवतु यत्पुण्डरिस्रजां प्रयच्छति साक्षादेव दीक्षा तपसि अवरुन्धे दशभिर्वत्सधरैः सोमं क्रीणाति दशाक्षरा विराट् अन्नं विराट् विराजैवान्नाद्यमवरुन्धे मुष्करा भवन्ति सेन्द्रत्वाय दशपेयो भवति अन्नाद्यस्यावरुध्ये शतं ब्राह्मणाः पिबन्ति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति सप्तदशस्तोत्रं भवति सप्तदशः प्रजापतिः प्रजापतेरात्यै प्राकाशावध्वर्यवे ददाति प्रकाशमेवैरङ्गमयति स्रजमुद्गात्रे येवास्मै वासयति रुक्मगोहोत्रे आदित्यमेवास्मा उन्नयति अश्वं प्रस्तोतृप्रतिहर्तृभ्याम् प्राजापत्यो वा अश्वः प्रजापतेरात्यै द्वादशपष्ठो हि ब्रह्मणे आयुरेवावरुन्धे वशां मैत्रावरुणाय राष्ट्रमेव वश्यकः अशभं ब्राह्मणाच्छकोसिने राष्ट्रमेवेन्द्रियाव्यकः वाससीनेष्टापोतृभ्याम् पवित्रे एवास्यैते स्थूर्यवाचितमच्छाभाकाय अन्तत एव वरुणमवयजते अनड्वाहमग्नीधे वह्निर्वा अनड्वान् वह्निरग्नीत्
वह्निनैव वह्नियज्ञस्यावरुन्धे इन्द्रस्य शुशुवाणस्य त्रेधेन्द्रियम् वीर्यम् परापतत् भृगुस्तृतीयमभवत् श्रायन्तीयम् तृतीयम् सरस्वती तृतीयम् भार्गवो होता भवति श्रायन्तीयम् ब्रह्मसामम् भवति वारवन्तीयमग्निष्टोमसामम् सारस्वतीरपो गृह्णाति इन्द्रियस्य वीर्यस्यावरुध्ये श्रायन्तीयम् ब्रह्मसामम् भवति इन्द्रियमेवास्मिन् वीर्यग्श्रयति वारवन्तीयमग्निष्टोमसामम् इन्द्रियमेवास्मिन् वीर्यम् वारयति ईश्वरो वा एष दिशो नोन्मदितोः यन्दिशो नव्यास्थापयन्ति दिशामवेष्टयो भवन्ति दिक्ष्वेव प्रतिष्ठत्यनुन्मादाय पञ्चदेवता यजति पञ्चदिशः दिक्ष्वेव प्रतिष्ठति हविषो हविष इष्ट्वा बृहस्पत्यमभिघारयति यजमानदेवत्यो वै बृहस्पतिः यजमानमेव तेजसा समर्थयति आदित्याम् मलुहाम् गर्भिणीमालभते मारुतीम् वृष्णिम् वष्ठौहीम् विषम् चैवास्मै राष्ट्रम् च समीचे दधाति आदित्यया पूर्वया प्रचलति मारुत्योत्तरया राष्ट्र एव विषमनुबध्नाति उच्चैरादित्याया आश्रावयति उपागोषु मारुत्यै तस्मात् राष्ट्रम् विषमति वदति गर्भिण्यादित्या भवति इन्द्रियम् वै गर्भः राष्ट्रमेवेन्द्रियाव्यकः अगर्भा मारुति विड्वै मरुतः विषमेव निरिन्द्रियामकः देवासुराः संयत्ता आसन् ते देवा अश्विनो पोषनुवाचः सत्यगोसन्निधाय अनृतेनासुरानभ्यभवन् तेष्विभ्याम् भूष्णे पुरोडाशम् द्वादशकपालम् निरवपन् ततो वै ते वाचः सत्यमवारुन्धत यदश्विभ्याम् भूष्णे पुरोडाशम् द्वादशकपालम् निर्वपति अनृतेनैव भ्रातृव्यानभिभूय वाचः सत्यमवरुन्धे सरस्वते सत्यवाचे चरुम् पूर्वमेवोदितम् उत्तरेणाभिगृह्णाति सवित्रे सत्यप्रसवाय पुरोडाशम् द्वादशकपालम् प्रसूत्यै दूतान् प्रहिणोति आविद एता भवन्ति आविदमेवैनम् गमयन्ति अथो दूतेभ्य एव न छिद्यते तिसृधन्वगोशुष्कधृतिर्दक्षिणा समृद्ध्यै आग्नेयमष्टाकपालम् निर्वपति तस्माच्छिशिरे कुरु पञ्चालाः प्राञ्चो यान्ति सौम्यम् चरुम् तस्मात् वसन्तम् व्यवसायादयन्ति सावित्रम् द्वादशकपालम् तस्मात् पुरस्ताद्यवानागो सवित्रा विरुन्धते बृहस्पत्यम् चरुम् सवित्रैव विरुध्य ब्रह्मणाय वाना दधते काष्ठमष्टाकपालम् रूपाण्येव तेन कुर्वते वैश्वानरम् द्वादशकपालम् तस्मात् जघन्येनैदाघे प्रत्यञ्जः कुरु पञ्चालायान्ति सारस्वतम् शरम् निर्वपति तस्मात् प्रावृषि सर्वा वाचो वदन्ति पौष्णेन व्यवस्यन्ति मैत्रेण कृषन्ते वारुणेन विधृता आसते क्षैत्रपत्येन वाचयन्ते आदित्येनादधते
मासि मास्येतानि हवेगोषि निरूप्याणेत्याहुः तेनैवर्तोन् प्रयुङ्क्त इति अथो खल्वाहुः कः संवत्सरम् जीविष्यतीति षडेव पूर्वेद्युर्निरूप्याणि षडुत्तरेद्युः तेनैवर्तोन् प्रयुङ्क्ते दक्षिणारथवाहनवाहः पूर्वेषाम् दक्षिणा उत्तर उत्तरेषाम् संवत्सरस्यैवान्तो युनक्ति स्वर्गस्य लोकस्य समष्ट्यै आग्नेयमष्टाकपालम् निर्वपतिन्द्रियम् वीर्यम् परापतत् स यत्प्रथमम् निरष्ठेवत् तत्फलमभवत् यद्वितीयम् तद्बदरम् यत्तृतीयम् तत्कर्कन्धो यन्नस्तः स सिंहः यदक्ष्योः स शार्दूलः यत्कर्णयोः स वृषः य ऊर्ध्वः स सोमः या वाची सासुरा त्रयाः सक्तवो भवन्ति इन्द्रियस्यावरुध्ये त्रयाणि लोमानि कृषिमेवावरुन्धे त्रयो ग्रहाः वीर्यमेवावरुन्धे नाम्ना दशमे न वै पुरुषे प्राणाः नाभिर्दशमे प्राणा इन्द्रियम् वीर्यम् प्राणानेवेन्द्रियम् वीर्यम् यजमान आत्मन् धत्ते सीसेन क्लीवाच्छष्पाणि क्रीणाति न वा एतदयो न हिरण्यम् यत्सेसम् न स्त्री न पुमानो यत्क्लीबः न सोमो न सुरा यत्सौत्रामणे समृद्ध्यै स्वाद्वीन्त्वा स्वादुनेत्याह सोममेवैनाम् करोति सोमोऽस्यश्विभ्याम् पच्यस्व सरस्वत्यै पच्यस्वेन्द्राय सुत्राम्णे पच्यस्वेत्याह एताभ्योऽस्त्येषा देवताभ्यः पच्यते तिस्रः सगो सृष्टा वसति तिस्रो हि रात्रे क्रेतः सोमो वसति पुनातु ते परिश्रुतमिति यदुषा पुनातिव्यावृत्यै पवित्रेण पुनाति पवित्रेण हि सोमम् पुनन्ति वारेण शश्वतातनेत्याह वारेण हि सोमम् पुनन्ति वायुः पूतः पवित्रेणेति नैतया पुनीयात् व्यर्थात्येषा अधिपवित्रस्यैतया पुनीयात् कविरङ्गेत्यनिरुक्तया प्राजापत्यया गृह्णाति अनिरुक्तः प्रजापतिः प्रजापतेराप्त्यै एकयच्चा गृह्णाति एकदैव यजमाने वीर्यम् दधाति आश्विनम् धूम्रमालभते अश्विनौ वै देवानाम् भिषदौ ताभ्यामेवास्मै भेषजम् करोति सारस्वतम् मेषम् वाग्वै सरस्वती वाचैवैनम् भिषज्यति ऐन्द्रमृषभकोशेन्द्रत्राय यत्त्रिषु यूपेष्वालभेत बहिर्धास्मादिन्द्रियम् वीर्यम् दध्यात् भ्रातृव्यमस्मै जनयेत् एकयोपालभते एकदैवास्मिन्निन्द्रियम् वीर्यम् दधाति नास्मै भ्रातृव्यम् जनयति नैतेषाम् पशूनाम् पुरोडाशा भवन्ति ग्रहपुरोडाशाह्येते
युवगोसुराममश्विनेति सर्वदेवत्येयाज्यानुवाक्ये भवतः सर्वा एव देवताः प्रीणाति ब्राह्मणम् परिक्रीणीयादुच्छेषणस्य पातारम् ब्राह्मणाह्याहुत्या उच्छेषणस्य पाता यदि ब्राह्मणम् न विन्देत् वल्मीकवपायामवनयेत् सैव ततः प्रायश्चित्तिः यद्वै सौत्रामण्ये व्यर्थम् तदस्यै समृद्धम् नानादेवत्याः पशवश्च पुरोडाशाश्च भवन्ति समृद्ध्यै ऐन्द्रः पशूनामुत्तमो भवति ऐन्द्रः पुरोडाशानाम् प्रथमः इन्द्रिये एवास्मै समीचे दधाति पुरस्तादनो याजानाम् पुरोडाशैः प्रचरति पशवो वै पुरोडाशाः पशूनेवावरुन्धे ऐन्द्रमेकादशकपालम् निर्भवति इन्द्रियमेवावरुन्धे सावित्रम् द्वादशकपालम् प्रसूत्ये वारुणम् दशकपालम् अन्तत एव वरुणमवयजते वडभादक्षिणा उत वा एषाश्वनो सूते उताश्वकरम् उत सोम उत सुरा यत्सौत्रामणे समृद्ध्ये बारहस्पत्यम् पशुम् चतुर्थमतिपभितस्यालभते ब्रह्म वै देवानाम् बृहस्पतिः ब्रह्मणैव यज्ञस्य व्यर्थमपि लभति पुरोडाशवानेश पशुर्भवति न ह्येतस्य ग्रहम् गृह्णन्ति सोमप्रतीकाः पितरस्तृप्नुतेति शतातृह्णायागो समवनयति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति दक्षिणेऽग्नौ जुहोति पापवस्य सस्य व्यावृत्यै हिरण्यमन्तराधारयति पूषामेवैनाम् जुहोति शतमानम् भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति यत्रैव शतातृह्णाम् धारयति तन्निदधाति प्रतिष्ठित्यै पितॄन् वा एतस्येन्द्रियम् वीर्यम् गच्छति यगो सोमोऽधिपवदे पितॄणाम् याज्यानुवाक्याभिरुपतिष्ठते यदेवास्य पितॄनिन्द्रियम् वीर्यम् गच्छति तदेवावरुन्धे तिसृभिरुपतिष्ठते तृतीये वा इतो लोके पितरः तानेव प्रीणाति अथो त्रीणि वै यज्ञस्येन्द्रियाणि अद्धर्युर्होता ब्रह्मा उपतिष्ठन्ते यान्येव यज्ञस्येन्द्रियाणि तैरेवास्मै भेषजम् करोति अग्निष्टोममग्र आहरति यज्ञमुखम् वा अग्निष्टोमः यज्ञमुखमेवारभ्य सममाक्रमते अथैषोऽभिषेधनीयश्चतुस्त्रिगोषपवमानो भवति त्रयस्त्रिगोषद्वै देवताः ता एवाप्नोति प्रजापतिश्चतुस्त्रिगोषः तमेवाप्नोति सगोषर एष स्तोमा नाम यथा पूर्वम् यद्विषमास्तोमाः एतावानु वै यज्ञः यावान् पवमानाः अन्तःश्लेषणन्त्वा अन्यत् यत्समाः पवमानाः तेनासगोषरः तेन यथा पूर्वम् आत्मनैवाग्निष्टोमेनर्धोति आत्मना पुण्यो भवति प्रजा वा उत्थानि
पशव उत्थाने यदुक्थ्यो भवत्यनुसन्तत्यै उपत्वा जामयो गिर इति प्रतिपद्भवति वाग्वै वायुः वाच एवैषोऽभिषेकः सर्वासामेव प्रजानागो सूयते सर्वः एनम् प्रजाराजेति वदन्ति एतमुत्यन्दशक्षिप इत्याह आदित्या वै प्रजाः प्रजानामेवैतेन सूयते यन्ति वा एते यज्ञमुखान् ये सम्भार्या अक्रन्न यदाह भवस्व वाचो अग्र्य इति तेनैव यज्ञमुखान्नयन्ति अनुष्टुक् प्रथमा भवति अनुष्टुगोत्तमा वाग्वा अनुष्टुक् वाचैव प्रयन्ति वाचोद्यन्ति उद्वदेर्भवन्ति उद्वद्वा अनुष्टुभो रूपम् आनुष्टुभो राजन्यः तस्मादुद्वदेर्भवन्ति सौर्यनुष्टुगोत्तमा भवति स्वर्गस्य लोकस्य सन्तत्यै यो वै सवादेति नैनगो सव उपनमति यः सामभ्ययेति पापीयान् सुषुवाणो भवति एतानि खलु वै सामानि यत्पृष्ठानि भवन्ति तैरेव सवान्नैति यानि देवराजानागो सामानि तैरमुष्मिल्लोकार्धोति यानि मनुष्यराजानागो सामानि तैरस्मिल्लोकार्धोति उभयोरेव लोकयोरुद्धोति देवलोके च मनुष्यलोके च एकविगुंशोऽभिषेचनीयस्योत्तमो भवति एकविगुंशः केशवपनीयस्य प्रथमः सप्तदशोदशपेयः विद्वा एकविगुंशः राष्ट्रगो सप्तदशः विष एवैतन्मध्यतोऽभिषिच्यते तस्माद्वा एष विषाम् प्रियः विशो हि मध्यतोऽभिषिच्यते यद्वा एनमदो दिशोऽनुव्यास्थापयन्ति तत्स्वर्गम् लोकमभ्यारोहति यदिमल्लोकम् न प्रत्यवरोहेत् अतिजनम् वेयात् उद्वामाद्येत् यदेष प्रतीचेन स्तोमो भवति इममेव तेन लोकम् प्रत्यवरोहति अथो अस्मिन्नेव लोके प्रतिष्ठत्यनुन्मादाय इयम् वैरजता असौ हरिणी यद्रुक्मौ भवतः आभ्यामेवैनमुभयतः परिगृह्णाति वरुणस्य वा अभिषिच्यमानस्यापः इन्द्रियम् वीर्यम् निरघ्नन् तत्सुवर्णगो हिरण्यमभवतु यद्रुक्ममन्तर्दधाति इन्द्रियस्य वीर्यस्यानुर्घाताय शतमानो भवति शतक्षरः शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति आयुर्वै हिरण्यम् आयुष्या एवैनमभ्यतिक्षरन्ति तेजो वै हिरण्यम् तेजस्या एवैनमभ्यतिक्षरन्ति वर्चो वै हिरण्यम् वर्चस्या एवैनमभ्यतिक्षरन्ति अप्रतिष्ठितो वा एष इत्याहुः यो राजसूयेन यजत इति यदा वा एष एनेन द्विरात्रेण यजते अथ प्रतिष्ठा अथ संवत्सरमाप्नोति यावन्ति संवत्सरस्याहोरात्राणि तावतीर्हेतस्य स्तोत्रीयाः अहोरात्रेष्वेव प्रतिष्ठति अग्निष्टोमः पूर्वमहर्भवति
अधिरात्र उत्तरम् नानैवाहोरात्रयोः प्रतितिष्ठति पौर्णमास्याम् पूर्वमहर्भवति यष्टकायामुत्तरम् नानैवार्धमासयोः प्रतितिष्ठति अमावास्यायाम् पूर्वमहर्भवति उद्दृष्ट उत्तरम् नानैव मासयोः प्रतितिष्ठति अथो खलु ये एव समानपक्षे पुण्याहे स्याताम् तयोः कार्यम् प्रतिष्ठित्यै अपशव्योद्विरात्र इत्याहुः द्वे एते छन्दसि गायत्रम् छत्रैष्टुभम् च जगति मन्तर्यन्ति न तेन जगति कृतेर्याहुः यदेनाम् तृतीयसवने कुर्वन्तीति यदा वा एषा हीनस्याहर्भजते सान्नस्य भासवनम् अथैव जगति कृता अधवशव्यः वृष्टिर्वा एष द्विरात्रः य एवम् विद्वान् द्विरात्रेण यजते व्येवास्मा उच्छति अथोतम एवापहते अग्निष्टोममन्तत आहरति अग्निः सर्वा देवताः देवतास्वेव प्रतितिष्ठति नमः हरिः ओम् अङ्गिरसो वै सत्रमासता तेषाम् पुष्ट्यर्घर्मधुगासीत् सज्जीषेणाजीवत ते ब्रुवन् कस्मै नु सत्रमास्महे ये स्या ओषधेर्न जनयाम इति ते दिवो वृष्टिमसृजन्त यावन्तस्तोका अवापद्यन्त तावतीरोषधयो जायन्त ता जाताः पितरो विषेणालिम्पन् तासाम् जद्धारुप्यन्तीत् ते ब्रुवन् कैदमित्थमकरिति वयम् भागधेयमिच्छमाना इति पितरो ब्रुवन् किं वो भागधेयमिति अग्निहोत्र एव नोऽप्यस्त्वित्यब्रुवन् तेभ्य एतद्भागधेयम् प्रायच्छन् यद्धुत्वा निमार्ष्टि ततो वैत ओषधीरस्वदयन् य एवम् वेद स्वदन्ते स्मा ओषधयः ते वत्समुपावसृजन् इदन्नो हर्यम् प्रजापयेति सोऽब्रवीत्वरम् वृणै दशमारात्रिर्जातन्न दोहन् आसङ्गवम् मात्रा सहचराणीति तस्माद्वत्सम् जातम् दशरात्रेर्न दुहन्ति आसङ्गवम् मात्रा सहचरति वारे वृतगृह्यस्य तस्माद्वत्सगो सगो सृष्टधयगो रुद्रो घातुकः अतिः सन्धान्धयति प्रजापतिरग्निमसृजत तम् प्रजा अन्वसृज्यन्त तमभागौपास्त सोऽस्य प्रजाभिरपाक्रामतो तमवररुत्समानोऽन्वयेत् तमवरधन्नाशक्नोत् सवपोदप्यत सोऽज्ञरुपारमतातापि वयस्य प्रजापतिरिति सरराटादुदमृष्टा तद्धृतमभवत् तस्माद्यस्य दक्षिणतः केशा उन्मृष्टाः तान् ज्येष्ठलक्ष्मी प्राजापत्येत्याहुः यत्र राटादुदमृष्टा तस्माद्राटे केशा न सन्ति तदग्नौ प्रागृह्णात् तद्व्यचिकित्सत् जुहवानी माहौषामिति
तद्विचिकित्सायै जन्म य एवं विद्वान् विचिकित्सति वसीय एव चेतयते तं वागभ्यवदज्जुहुदीति सोऽब्रवीत् कस्त्वमसीति स्वैव ते वागित्यब्रवीत् सोऽजुहोत्स्वाहेति तत्स्वाहाकारस्य जन्म य एव स्वाहाकारस्य जन्म वेद करोति स्वाहाकारेण वीर्यम् यस्यैवं विदुष स्वाहाकारेण जुह्वति भोगायैवास्य हुतं भवति तस्याहुत्यै पुरुषमसृजत द्वितीयमजुहोत् स्वाश्वमसृजत तृतीयमजुहोत् सकामसृजत चतुर्थमजुहोत् सोमिमसृजत पञ्चममजुहोत् सोजामसृजत सोऽग्निरबिभेत् आहुतिभिर्वैवाप्नोतीति स प्रजापतिम् पुनः प्राविशत् तं प्रजापतिरब्रवीत् जायस्वेति सोऽब्रवीत् किं भागधेयमभिजनिष्य इति तुभ्यमेवेदगो याता इत्यब्रवीत् स एतद्भागधेयमभ्यजायत यज्ञहोत्रम् तस्मादग्निहोत्रमुच्यते तद्धूयमानमादित्योऽब्रवीत् माहौषीः उभयोर्वैनावेतदिति सोऽग्निरब्रवीत् कथं नौ होष्यन्तीति सायमेव तुभ्यम् जुहवन्नो प्रातर्मह्यमित्यब्रवीत् तस्मादग्नये सायगो हूयते सूर्याय प्रातः आग्नेयी वै रात्रिः ऐन्द्रमः यदनुदिते सूर्ये प्रातर्जुहुयात् उभयमेवाग्नेयज्ञः स्यात् उदिते सूर्ये प्रातर्जुहोति तथा सायगो हूयते सूर्याय प्रातः रात्रिम् वा अनुप्रजाः प्रजायन्ते यत्सायम् जुहोति प्रैवतेन जायते उदिते सूर्ये प्रातर्जुहोति प्रत्येव तेन तिष्ठति प्रजापतिरकामयथ प्रजायेति स एतदग्निहोत्रम् मिथुनमपश्यत् तदुदिते सूर्ये जुहोत् यजुषान्यत् तूष्णीमन्यत् ततो वै स प्राजायत यस्यैवं विदुष उदिते सूर्येऽग्निहोत्रम् जुह्वति प्रैव जायते अथो यथा दिवा प्रजानन्नेति तादृगेव तत् अथो खल्वाहुः यस्य वै द्वौ पुण्यौ गृहे वसतः यस्तयोरन्यगो राधयत्यन्यन्न उभौ वा वसता मृच्छतीति अग्निम् वादित्यः सायम् प्रविशति तस्मादग्निर्दूरान्नक्तम् ददृशे उभे तेजसि सम्पद्येते उद्यन्तम् वादित्यमग्निरनुसमारोहति तस्माद्धूम एवाग्नेर्दिवा ददृशे यदग्नये सायम् जुहुयात् आसूर्याय वृश्चेत यत्सूर्याय प्रातर्जुहुयात् आग्नये वृश्चेत देवताभ्यः समदम् दध्यात् अग्निर्ज्योतिर्ज्योतिः सूर्यः स्वाहेत्येव सायगो होतव्यम् सूर्यो ज्योतिर्ज्योतिरग्निः स्वाहेति प्रातः तथोभाभ्यागो सायगो हूयते उभाभ्याम् प्रातः न देवताभ्यः समदम् दधाति अग्निर्ज्योतिरित्याह अग्निर्वैरेतोधाः
प्रजा ज्योतिरित्याह प्रजा एवास्मै प्रजनयति सूर्यो ज्योतिरित्याह प्रजास्वेव प्रजाता सुरेतो दधाति ज्योतिरग्निः स्वाहेत्याह प्रजा एव प्रजाता अस्याम् प्रतिष्ठापयति तूष्णीमुत्तरामाहुतिम् जुहोति मिथुनत्वाय प्रजात्यै यदुदिते सूर्ये प्रातर्जुहुयात् यथा निधये प्रद्रुताय शून्याय वसताय हार्यगो हरन्ति तादृगेव तत् क्वाह ततस्तद्भवतीत्याहुः यत्स न वेद यस्मै तद्धरन्तीति तस्माद्यदौषसञ्जुहोति तदेव सम्प्रति अथो यथा प्रार्थमौषसम् परिवेवेष्टि तादृगेव तत् एषः यदग्निः पत्नी स्थाली यन्मध्येऽग्नेरधिश्रयेत् रुद्राय पत्नीमपि दध्यात् प्रमायुका स्यात् उदीचोऽङ्गारान् निरोह्याधिश्रयते पत्न्यैव पीठाय व्यन्ताम् करोति तथा पत्न्यप्रमायुका भवति घर्मो वा एषो शान्तः आहरः प्रवृज्यते यदग्निहोत्रम् प्रतिषिञ्चेत् पशुकामस्य शान्तमिव हि पशव्यम् न प्रतिषिञ्चेत् ब्रह्मवर्चसकामस्य समिद्धमिव हि ब्रह्मवर्चसम् अथो खलु प्रतिषिच्यमेव यत्प्रतिषिञ्चति तत्पशव्यम् यज्जुहोति तद्ब्रह्मवर्चसि उभयमेवाकः प्रच्युतम् वा एतदस्माल्लोकात् अगतम् देवलोकम् यच्छ्रुतगो हविरनभिघारितम् अभिद्योतयति अभ्येवैनद्घारयति अथो देवत्रैवैनद्गमयति पर्यग्निकरोति रक्षसामपहत्यै त्रिः पर्यग्निकरोति त्रया वृद्धियज्ञः अथो वेद्ध्यत्वाय यत्प्राचीनमुद्वासयेत् यजमानगोषु चार्पयेत् यद्दक्षिणा पितृदेवत्यग्ः स्यात् यत्प्रत्यगो पत्नीगोषु चार्पयेत् उदीचेनमुद्वासयति एषा वै देवमनुष्याणागोशान्तादिको तामेवैन तनोद्वासयति शान्त्यै वर्त्म करोति यज्ञस्य सन्तत्यै निष्ठपति उपैव तत्स्तृणाति चतुर्नयति चतुष्पादः पशवः पशूनेवावरुन्धे सर्वान् पूर्णानुन्नयति सर्वे हि पुण्याराद्धाः अनोच उन्नयति प्रजाया अनोचेनत्वाय अनोच्येवास्य प्रजार्धुका भवति संमृशति व्यावृत्ति नाहोष्यन्नुपसादयेत् यदहोष्यन्नुपसादयेत् यथान्यस्मा उपनिधाय अन्यस्मै प्रयच्छति तादृगेव तत् आस्मै वृष्ट्येत यदेवगारः पत्येऽधिश्रयते तेन गारः पत्यम् प्रीणाति अग्निरबिभेत् आहुतयो मात्येष्यन्तीति स एतागो समिधमपश्यत् तामाधत्ता ततो वा अग्न्यावाहुतयो ध्रियन्त यदेन गो समयच्छत् तत्समिधः समित्रम् समिधमादधाति समेवैनयच्छति आहुतीनाम् धृत्यै अथो अग्निहोत्रमेवेद्भवत्करोति आहुतीनाम् प्रतिष्ठित्यै ब्रह्मवादिनो वदन्ति
यदेकागो समिधमाधाय द्वे आहुति जुहोति अथ कस्यागो समिधि द्वितीयामाहुतिम् जुहोतीति यद्वे समिधा वा दध्यात् भ्रातृव्यमस्मै जनयेत् एकागो समिधमाधाय यजुषाण्यामाहुतिम् जुहोति उभे एव समित्वति आहुति जुहोति नास्मै भ्रातृव्यम् जनयति आदीप्तायाम् जुहोति समिद्धमिव हि ब्रह्मवर्चसम् अथो यथातिथिम् ज्योतिष्कृत्वा परिवेवेष्टि तादृगेव तत् चतुर्नयति द्विर्जुहोति तस्मात् द्विपाच्चतुष्पादमर्ति अथो द्विपद्येव चतुष्पदः प्रतिष्ठापयति उत्तरावतीम् वै देवा आहुतिमजुहवुः हरिः ओम् श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम्